श्रीगणेशाय नमः। अथ श्री राहुकेतु कवचम्। सर्वप्रथम राहु कवचम्। ॐ अस्य श्री राहु कवचस्तोत्रमन्त्रस्य चन्द्रमा ऋषिः, अनुष्टुप् छन्दः, रां बीजं, नमः शक्तिः, स्वाहा कीलकं, राहु प्रीत्यर्थं जपे विनियोगः। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं, सैहिकेयं करालास्यं लोकानाम् अभयप्रदं, नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः, चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान्, नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम, जिह्वा मे सिंहिका सूनुः कण्ठं मे कण्ठिनाघ्रिकः, भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ, पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः, कटिं मे विकटः पातु उरु मे सुरपूजितः, स्वर्भानुर्जानुनी पातु जङ्घे मे पातु जाड्यः, गुल्फौ ग्रहपतिः पातु पादौ मे भीषणाकृतिः, सर्वाणि अङ्गानि मे पातु नीलश्चन्दनभूषणः। रोहिरिदं कवचमृद्धिवस्तुदं यो भक्ता पठत्यनुदिनं नियतः शुचिः सन प्राप्नोति कीर्तिमतुलां श्रियवृद्धिमायुर्आरोग्यमात्मविजयं च हितत्प्रसादात्। इति श्रीमहाभारते धृतराष्ट्रसञ्जयसंवादे द्रोणपर्वणि राहुकवचं सम्पूर्णम्। केतुग्रहकवचम्। ॐ अस्य श्रीकेतुकवचस्तोत्रमन्त्रस्य त्र्यम्बकऋषिः, अनुष्टुप् छन्दः, केतुर्देवता, कं बीजं, नमः शक्तिः, केतुरिति कीलकं, केतुप्रीत्यर्थं जपे विनियोगः। केतुकरालवदनं चित्रवर्णं किरीटिनं, प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं, चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः, पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः, घ्राणं पातु सुवर्णाभश्चिबुकं सिंहकासुतः, पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः, हस्तौ पातु श्रेष्ठः कुक्षिं पातु महाग्रहः, सिंहासनः कटिं पातु मध्यं पातु महासुरः, उरुं पातु महाशीर्षो जानुनी मेतिकोपनः, पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। य इदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। इति श्रीब्रह्माण्डपुराणे केतुकवचं सम्पूर्णम्।